अग्रिमः श्लोकः। तदनुचरणचारी दारकैः साकमारात् निलयततिषु खेलन् बालचापल्यशाली भवनशुकबिडालान् वत्सकांश्चानुधावन् कथमपि कृतहासैः गोपकैर्वारितो भूः। तदनु चरणचारी दारकैः साकम् आरात् निलयततिषु खेलन् बालचापल्यशाली भवनशुकबिडालान् वत्सकान् च अनुधावन् कथम् अपि कृतहासैः गोपकैः वारितः अभूः इति पदविभागः। तदनन्तरं कृष्णस्य बालक्रीडाः एव, उत्तिष्ठति पतति इत्यादिकम् अभवत्। माता आनीय पुनः उन्नीय सा स्तन्यं ददाति। पुनः तदनन्तरम् अग्रिमकाले तदनु चरणचारी सन्, आरम्भे जानुचारी आसीत्, इदानीं तु चरणचारी अस्ति, पादाभ्यां सञ्चरन् अस्ति। तदनु चरणचारी सन् दारकैः साकम्, खेलितुम् अन्ये बालाः अपेक्षिताः। गोकुले सन्ति एव ते बालाः, दारकाः बालाः। तैः दारकैः सह खेलन् क्रीडन्। आरात् इति एकम् अव्ययम्। आरात् दूरसमीपयोः इति, दूरम् इत्यर्थेपि प्रयोगः क्रियते, समीपे इत्यर्थेपि प्रयोगः क्रियते। तत्र समीपे इति अर्थं गृह्णीमः। तदनन्तरं निलयततिषु आरात् खेलन्। निलयततिषु, निलयः गृहं, गृहाणां ततिः पङ्क्तिः। गोकुलम् इत्युक्ते पार्श्वे पार्श्वे बहूनि गृहाणि आसन्, अतः निलयानां ततिः आसीत्। अतः निलयततिषु खेलन् क्रीडन् भवान्। कीदृशः? बालचापल्यशाली, बालत्वमस्ति, बालकानां यत् चापल्यमस्ति तादृशचापलेन शालते, श्लाघ्यते, तादृशः बालचापल्यशाली सन् क्रीडन् आसीत्। तर्हि बालचापलं कीदृशं? चापलं चापल्यम् इति शब्दद्वयमपि अस्ति। बालचापल्यं कीदृशम् आसीत् इति चेत् कविः वदति भवनशुकबिडालान् वत्सकांश्चानुधावन्। तेषां गोपानां भवनेषु केषाञ्चित् गृहेषु शुकाः भवन्ति, केषुचित् गृहेषु बिडालाः भवन्ति, मार्जालाः भवन्ति। पुनः प्रायः सर्वेषु गृहेषु वत्सकाः भवन्ति। अत्यन्तं लघुः, धेनूनाम् अर्भकाः एव वत्साः, तत्र अत्यन्तं लघवः चेत् वत्सकाः। तान् अनुधावन्। इदानीमपि वयं बालकानां स्वभावं पश्यामः। यदि मार्जालं पश्यन्ति, मार्जालस्य पृष्ठतः धावन्ति। शुनकं पश्यन्ति चेत् शुनकस्य पृष्ठतः अनुसरणं कुर्वन्ति। एवमेव गोवत्सं पश्यन्ति चेत् पृष्ठतः अनुधावनं कुर्वन्ति। एवमेव अयं कृष्णः भवनस्थितानां शुकानां बिडालानां वत्सकानां च अनुधावनं कुर्वन् कथमपि कृतहासैः गोपकैः वारितः अभूः। तस्य दर्शनेन गोपाः सर्वेपि कृतहासाः अभूः, हासं कुर्वन्ति स्म। कथम् अनुसरति अयं बालः इति ते हासं कुर्वन्ति स्म, कृतहासाः भवन्ति स्म। किन्तु हासं कुर्वन्ति, अनन्तरं तेषां मनसि किञ्चित् भयमपि अस्ति। इदानीं बिडालेन सह क्रीडा यद्यपि सन्तोषं जनयति, किन्तु कदाचित् बिडालः तस्य नखैः किमपि पीडां कुर्यात्, कामपि पीडां दद्यात्, तद्भयमपि अस्ति एव। तथैव वत्सानां पृष्ठतः अनुधावनं करोति चेत् वत्साः एव किमपि कुर्युः,
अथवा वत्सानां मातरः धेनवः किमपि कुर्युः, अतः तेषां भयमस्ति, तस्मात् कारणात् ते आगत्य कृष्णं वारयन्ति, तथा मा करोतु इति वारयन्ति। एवं सः कथमपि कृतहासैः गोपकैः वारितः अभूत्। भवान् वारितः अभूत्। त्वम् इति इदानीम् अत्र त्वं वारितः अभूः भगवन्तम् उद्दिश्य एव कविः वदन् अस्ति। एवं हासं कुर्वद्भिः गोपकैः भवान् वारितः अभूत्। अन्वयः एवं वक्तव्यः। तदनन्तरं चरणचारी सन् पादाभ्यां सञ्चारं कुर्वन् भवान् दारकैः साकं गोपालबालकैः सह निलयततिषु भवनानां पङ्क्तिषु आरात् समीपे एव बालचापल्यशाली सन् बाल्यस्य चापलं यदस्ति तादृशचापलेन युक्तः सन् खेलन् क्रीडन् भवान् भवनशुकबिडालान् भवने स्थितानां शुकानां बिडालानां वत्सकानां च अनुधावनं कुर्वन् भवान् कथमपि कृतहासैः गोपकैः हसद्भिः गोपैः वारितः अभूत्। भवान् वारितः अभूत् इति अस्य श्लोकस्य अर्थः। अग्रिमश्लोकः अस्ति हलधरसहितस्त्वं यत्र यत्रोपयातो विवशपतितनेत्राः तत्र तत्रैव गोप्यः विगलितगृहकृत्याः विस्मृतापत्यभृत्याः मुरहर मुहुरत्यन्ताकुला नित्यमासन्। हलधरसहितः त्वं यत्र यत्र उपयातः विवशपतितनेत्राः तत्र तत्र एव गोप्यः विगलितगृहकृत्याः विस्मृतापत्यभृत्याः मुरहर मुहुः अत्यन्ताकुलाः नित्यम् आसन्। कृष्णः एवं बालक्रीडाः कुर्वन् अग्रे अग्रे धावति। तदा गोप्यः याः सन्ति, गोपस्त्रियः गोपिकाः याः सन्ति, गोप्यः कृष्णमेव पुनः पुनः पश्यन्ति। यत्र यत्र सः गच्छति तत्र एव तासां दृष्टिः गच्छति। एतादृशः सुन्दरः शिशुः अस्ति, एवं विनोदक्रीडाः करोति, अतः सः शिशुरेव द्रष्टव्यः इति तासां दृष्टिः तत्रैव गच्छति। कथं दृष्टिः गच्छति इति चेत् कविः लिखति विवशपतितनेत्राः, तासां नेत्रे तत्रैव विवशतया पततः, इत्युक्ते स्वयमेव विवशाः भवन्ति ताः, अतः तासां नेत्रे विवशे भूत्वा तत्रैव पततः, नेत्रे नाम दृष्टिः इत्यर्थः। अतः कृष्णस्य एव दर्शनं करणीयमिति तासां दृष्टिः तत्रैव पतति। अतः विवशपतितनेत्राः सत्यः गोप्यः भवन्तमेव पुनः पुनः पश्यन्ति। हलधरसहितः त्वं, हलधरः बलरामः, बलरामेण सहितः त्वं यत्र यत्र उपयातः, यत्र यत्र गतः तत्र तत्र गोप्यः विवशपतितनेत्राः भवन्ति स्म। वशरहितं यथा स्यात् तथा तासां नेत्रे तत्र पततः स्म, अतः विवशपतितनेत्राः ताः भवन्ति स्म। तदा ताः किं कुर्वन्ति स्म इति चेत् विगलितगृहकृत्याः, कृष्णस्यैव दर्शनं यदा करणीयम् इत्यस्ति तदा गृहकृत्यादिकं करणीयं यदासीत्
तत्सर्वं विगलितं परित्यक्तम् अभवत् गृहकार्यादिकं किमपि अकुर्वत्यः विगलितगृहकृत्याः गृहकार्यं यत् करणीयमस्ति तत्सर्वं विगलितं परित्यक्तम् अभवत् इति एकं द्वितीयं तु अस्ति विस्मृतापत्यभृत्याः तासाम् अपत्यानि स्युः पुत्रः वा पुत्री वा अपत्यानि सन्ति तथैव तासां भृत्याः अपि स्युः तत्सर्वमपि विस्मृतवत्यः सेवकाः सन्ति भृत्याः सन्ति भृत्यान् उद्दिश्य किमपि कार्यं कारणीयम् इत्यादिकं भवति खलु तत्सर्वं विस्मृतवत्यः सत्यः विस्मृतापत्यभृत्याः अनन्तरम् अत्यन्तम् आकुलाः आसन् नित्यम् आसन् अत्यन्तं तृष्णाकुलाः कस्मिन् विषये आकुलाः इति चेत् कृष्णस्यैव दर्शनं करणीयम् अन्यत् किमपि न द्रष्टव्यं तस्य एव चेष्टाः बाललीलाः याः भवन्ति ताः एव पश्यन्त्यः कालं यापयेम इति चिन्तयन्त्यः ताः अन्यत् सर्वमपि विस्मृतवत्यः आसन् कविः वदति हलधरसहितः त्वं बलरामेण सहितः भवान् यत्र यत्र उपयातः यत्र यत्र गतः तत्र तत्र गोप्यः विवशपतितनेत्राः सत्यः विवशाः सत्यः नेत्रे विवशे जाते तादृश्यः भूत्वा विवशपतितनेत्राः सत्यः विगलितगृहकृत्याः गृहकृत्यं यदस्ति तत्सर्वं विगलितं जातं तादृश्यः सत्यः विस्मृतापत्यभृत्याः अपत्यानि भृत्याश्च विस्मृतवत्यः भूत्वा मुहुरपि नित्यम् अत्यन्तम् आकुलाः आसन् एकवारं दर्शनेन तृप्ताः न जाताः पुनरपि द्रष्टव्यम् इति आकुलाः एव पुनरपि आसन् मुरहर इति एकं पुनः सम्बोधनं मुरनामकस्य राक्षसस्य मारणं कृतवान् अतः कृष्णः मुरारिः अस्ति मुरहरः तस्य सम्बोधनं ये मुरहर गोप्यः एतादृश्यः आसन् अग्रे प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदययुवतिलोकैः अर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धमप्यापिबस्त्वम् प्रतिनवनवनीतं गोपिका दत्तम् इच्छन् कलपदम् उपगायन् कोमलं क्वापि नृत्यन् सदययुवतिलोकैः अर्पितं सर्पिः अश्नन् क्वचन नवविपक्वं दुग्धम् अपि आपिबः त्वम् इति पदविभागः एतादृशं कृष्णं दृष्ट्वा गोपिकाः किं कुर्वन्ति इति चेत् तस्मै नवनीतं यच्छन्ति सन्तोषेण नवनीतं यच्छन्ति कीदृशं नवनीतम् इति चेत् प्रतिनवनवनीतं प्रतिनवं प्रत्यग्रम् अत्यन्तं फ्रेश् इदमिदानीं निष्पादितमस्ति तादृशं नवनीतं प्रतिनवनवनीतं गोपिकाः यच्छन्ति गोपिका दत्तं गोपिकाभिः दत्तं यत् प्रतिनवनवनीतं प्रत्यग्रं नवनीतं यदस्ति तद् इच्छन् भवान् तद् नवनीतमपि इच्छति तदिच्छन् अनन्तरं कलपदमुपगायन् नवनीतस्य भक्षणमपि कुर्वन् सः किञ्चित् गायति किं पदं गायति इति चेत् कलपदं गायति अस्पष्टं च मधुरं यदस्ति तद् कलम् इति कथ्यते कलं
इत्युक्ते अस्पष्टं मधुरं किञ्चित् गायन्, कलपदम् उपगायन्, कोमलं क्वापि नृत्यन्। एवमेव कोमलं गायति अपि किञ्चित्, तथैव कुत्रचित् नृत्यमपि करोति। अतः कलपदम् उपगायन् कोमलं क्वापि नृत्यन्, कुत्रचित् नृत्यमपि कुर्वन् भवान्। अनन्तरं सदययुवतिलोकैः अर्पितं सर्पिरश्नन्। युवतयः सन्ति, युवतीनां समूहः युवतिलोकः। सः किं करोति इति चेत् सदयम् अत्यन्तं दयया कृष्णाय सर्पिः यच्छन्ति। सर्पिः नाम घृतं। तादृशसर्पिः यदस्ति तदपि अश्नन् खादन्। अतः सर्पिः अश्नन् घृतं खादन्। कीदृशं घृतम् इति चेत् सदययुवतिलोकैः अर्पितं। दयापूर्णाः युवत्यः कृष्णे अत्यन्तं दयां प्रदर्शयन्त्यः ताः तस्मै घृतं यच्छन्ति, अतः अर्पयन्ति। सदययुवतिलोकैः अर्पितं सर्पिः अश्नन्, तादृशं घृतमपि भवान् अश्नन् खादन्, अश्नाति अश्नन्। अनन्तरं क्वचन नवविपक्वं दुग्धमपि आपिबः त्वं। पुनः कुत्रचित् दुग्धमपि पीतवान्। कीदृशं दुग्धम् इति चेत् तदपि नवविपक्वम्, इदमिदानीं पक्वं जातम्, इत्युक्ते इदानीमेव दुग्धम् इत्यर्थः, इदानीमेव दोहनं कृतं, तादृशं नवविपक्वं दुग्धमपि त्वम् आपिबः। अपिबः एव आङ् इति उपसर्गः, सम्यक् पीतवान् इत्यर्थः। अतः कृष्णः नवनीतं खादितवान् इति प्रथमपङ्क्तौ वर्णनमस्ति। तस्मिन् समये कलपदं गायन् मधुरं गायन् नृत्यन्नपि आसीत्। अनन्तरं युवतिभिः दत्तं घृतमपि खादन्नासीत्। कुत्रचित् पुनः सः सद्यः निष्पादितं दुग्धमपि पिबन्नासीत्। एवं भवान् दुग्धमपि आपिबः, पीतवान्। अन्वयः एवं प्रतिनवनवनीतं गोपिका दत्तं प्रतिनवनवनीतम् इच्छन् कोमलं कलपदम् उपगायन् क्वापि नृत्यन् सदययुवतिलोकैः अर्पितं सर्पिः अश्नन् क्वचन नवविपक्वं दुग्धं त्वम् आपिबः। सर्पिः इत्येकः शब्दः अस्ति घृतम् इत्यर्थः। व्याकरणपाठे सर्पिष्टमम् इति एकम् उदाहरणं तत्र दीयते। प्रायशः स्तोष्टुनाष्टुः इति सूत्रस्य विवरणसमये उदाहरणत्वेन सर्पिषु तमं सर्पिष्टमम् इति भवति। तत्र सर्पिः नाम घृतं, तत्र अत्यन्तं श्रेष्ठं घृतम् इत्यर्थे सर्पिष्टमम् इति शब्दः भवति। अस्तु, नाम सर्पिः इति घृतम् इति अर्थः। अग्रिमम् मम खलु बलिगेः याचनं जातमास्ताम् इह पुनरबलानाम् अग्रतो नैव कुर्वे इति विहितमतिः किं देव सन्त्यज्य याञ्चाम् दधिघृतमहरस्त्वं चारुणा चोरणेन। मम खलु बलिगेः याचनं जातम् आस्ताम् इह पुनः अबलानाम् अग्रतः नैव कुर्वे इति विहितमतिः किं देव सन्त्यज्य याञ्चाम् दधिघृतम् अहरः त्वं। एकमुद्रणदोषः जातः अस्ति। दधिघृतमहरस्त्वं, सकारस्य अनन्तरम् एकः तकारोपि आवश्यकः। दधिघृतमहरस्त्वं चारुणा चोरणेन। अतीव सुन्दरमस्ति। कविः कल्पनां करोति अत्र कृष्णः किमर्थं चौर्यं कृतवान्। याचनां यदि करोति काचित् गोपी तस्मै
नवनीतं वा दधि वा घृतं वा दद्यादेव खलु किमर्थं याचनं कृतवान् इति चेत् कविः कल्पनां करोति कृष्णः चिन्तितवान् मम खलु बलिगेः याचनं जातं पूर्वं वामनावतारप्रसङ्गे बलिचक्रवर्तिनः गृहं गत्वा याचनां कृतवान् आसीत् पादत्रयपरिमितां भूमिं ददातु इति याचनां कृतवान् आसीत् अतः याचनाम् अहं पूर्वतने अवतारे कदाचित् कृतवान् एव बलिगेः याचनं जातं तस्मात् कारणात् तद् आस्तां भवतु नाम इदानीं पुनः याचनं न करिष्यामि इह पुनः अबलानामग्रतः नैव कुर्वे तस्मात् कारणात् इदानीम् अत्रापि आगत्य तत्रापि स्त्रीणां पुरतः अबलानामग्रतः याचनां न कुर्वे अहं याचनां न करिष्यामि न करोमि इति निर्णयं कृतवान् स्यात् इति वदति तथा निर्णयं कृतवान् इति न स्यात् इति कवेः कल्पना इति मम खलु बलिगेः याचनं जातमास्ताम् इह पुनः अबलानामग्रतः नैव कुर्वे याचनां न करिष्यामि इति विहितमतिः इति मतिं विधाय बुद्धिं कृत्वा इति विहितमतिः किं देव याञ्चां सन्त्यज्य तस्मात् कारणात् एव अत्र याञ्चां नाम याचनां परित्यज्य तर्हि याचना न क्रियते तर्हि एतानि वस्तूनि प्राप्तव्यानि कथं प्राप्तव्यम् इति चेत् तदर्थं चौर्यं कृतवान् दधिघृतमहरस्त्वं चारुणा चोरणेन तस्मात् कारणात् भवान् चोरणं कृतवान् चौर्यं कृतवान् तच्चौर्यं कीदृशम् इति चेत् चारु सुन्दरं चौर्यम् अतः चारुणा चौर्येण दधिघृतं त्वम् अत्र आहरः भवान् अत्र अपहृतवान् अतः यद्यपि भगवान् अत्र चौर्यमेव कृतवान् अस्ति तद् चौर्यमपि चारुचौर्यम् अस्ति तद् कृतवान् किमर्थं कृतवान् इति चेत् कविः कल्पनां करोति पूर्वं वामनावतारप्रसङ्गे बलिचक्रवर्तिनः गृहं गत्वा याचना कृता आसीत् इतः परं याचनां न करिष्यामि इति निर्णयं कृतवान् अतः अत्र आगत्य इदानीं याचनां विना दधिघृतादिकं चोरितवान् इति कविः कल्पनां करोति अतः मम खलु बलिगेः याचनं जातम् अतः आस्तां नाम भवतु इह पुनः अबलानामग्रतः नैव कुर्वे याचनां नैव करोमि कुरुते इत्यस्ति कुर्वे इति विहितमतिः इति निश्चितमतिः भवान् किम् अत्र याञ्चां सन्त्यज्य याचनाकार्यं परिहृत्य दधिघृतम् अहरः दधिघृतादिकं कृतवान् किम् इति प्रश्नं करोति अन्तिमः श्लोकः तव घृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं समम शमय रोगान् वातगेहाधिनाथ तव दधिघृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषः न अवकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यथाः त्वं सः मम शमय रोगान् वातगेहाधिनाथ इदानीम् अन्तिमश्लोकः अस्ति एवं भवान् यदा दधिघृतादिकं चोरितवान् तस्मिन् विषये दधिघृतमोषे मोषः नाम चौर्यं दधिघृतमोषः यः जातः तस्मिन् विषये घोषयोषा जनानां घोषः नाम आभीराणां निवासः गोपानां निवासः पल्ली घोषः इति कथ्यते घोषयोषा जनानां योषा नाम पुनः स्त्री आकारान्तस्त्रीलिङ्ग योषा इति शब्दः
घोषयोषा जनानां गोपालवसतौ स्थितानां तासां महिलानां भवतः दधिघृतमोषविषये तासां हृदि रोषः अपि नाभवत्, शोकः अपि नाभवत्। कृष्णः चौर्यं कृतवान् इति तस्यापि कस्यापि कोपः नागतः, चौर्यं कृतवान् इति दुःखमपि नाभवत्। किमर्थमिति चेत् रोषः वा शोकः वा अवकाशं न अभजत। रोषस्य वा शोकस्य वा तत्र स्थानमेव नासीत्, स्थानमेव न प्राप्नोत्। किमर्थम् इति चेत् कविः पुनः कल्पनां करोति, हृदयमपि मुषित्वा हर्षसिन्धौ न्यथाः त्वम्। भवान् किं कृतवान् इति आसीत् इति चेत् दधिघृतके चौर्यं केवलं न, तासां हृदयमपि मुषित्वा चोरयित्वा हर्षसिन्धौ न्यथाः, हर्षसागरे एव निमज्जितवान् आसीत्। अतः तासां हृदयम् इदानीं हर्षसागरे निमग्नमस्ति। एवं हर्षसागरे निमग्ने तासां हृदये इदानीं रोषस्य वा शोकस्य वा अवकाशः एव नासीत्। एकापि रोषमपि न कृतवती, शोकमपि न कृतवती। अतः अन्वयः तव दधिघृतमोषे, दध्नः घृतस्य च चौर्ये तस्य विषये घोषयोषा जनानां, गोपवसतौ स्थितानां योषा जनानां महिलानां हृदि, हृदये रोषः वा शोकः वा अवकाशं न अभजत। कोपः वा शोकः वा अवकाशं न प्राप्नोत्। किमर्थमिति चेत् तासां हृदयमपि मुषित्वा, हृदयमपि चोरयित्वा हर्षसिन्धौ, आनन्दसागरे भवान् न्यथाः, संस्थापितवान् आसीत्, भवान् न्यस्तवान् आसीत्, त्वं न्यथाः। तस्मात् कारणात् रोषोऽपि नागतः, कोपोऽपि नागतः। पुनः दशकस्य अन्तिमः श्लोकः। अतः कवि यथा पूर्वं वदति, सममशमय रोगान् वातगेहाधिनाथ, हे वातगेहाधिनाथ, वाताल एष गुरुपवनपुराधीश भगवन् कृष्ण मम रोगान् शमय, दूरीकरोतु इति प्रार्थनां कृतवान् अस्ति।